ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां पञ्चविंशः पाठः। पञ्चविंशः अकारान्तः पुल्लिङ्गः पञ्चविंशशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। पंचविंशः विशेषणं पाठः विशेष्यः। पंच च विंशतिश्च पंचविंशतिः पंचविंशतेः पूरणः पंचविंशः। 25वां पाठ वायसशृगालयोः। वायसशृगालयोः अकारान्तः पुल्लिङ्गः वायसशृगालशब्दः षष्ठी विभक्तिः द्विवचनं। वयते इति वायसः सृजति मायाम् इति शृगालः। वायसश्च शृगालश्च वायसशृगालौ तयोः वायसशृगालयोः। कौवे और सियार की कथा। अथैकदा कश्चित् वायसः कुतश्चिन् मांसखण्डम् अलभत। अथ अव्ययः एकदा अव्ययः कश्चित् अव्ययः वायसः अकारान्तः पुल्लिङ्गः वायसशब्दः प्रथमा विभक्तिः एकवचनं। कुतश्चित् अव्ययः मांसखण्डम् अकारान्तः पुल्लिङ्गः मांसखण्डशब्दः द्वितीया विभक्तिः एकवचनं। अलभत दुलभश् प्राप्तो धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कश्चित् विशेषणं वायसः विशेष्यः। मांसस्य खण्डः मांसखण्डः तं मांसखण्डम्। एक बार कोई कौवा किसी मांसखंड को प्राप्त किया। एनं मांसखंडम अधुना सुखेन भक्षयामि इति सः अचिन्तयत्। एनं सर्वनाम पुल्लिंग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। मांसखंडम अकारान्तः पुल्लिंगः मांसखंड शब्दः द्वितीया विभक्तिः एकवचनं। अधुना अव्ययः सुखेन अकारान्तः नपुंसकलिंग सुख शब्दः तृतीया विभक्तिः एकवचनं। भक्षयामि भक्ष अदने धातुः लट् लकार उत्तम पुरुषः एकवचनम् इति अव्ययः। सः सर्वनाम पुल्लिंग तत् शब्दः प्रथमा विभक्तिः एकवचनम्। अचिन्तयत् चिति संज्ञाने धातुः लङ् लकार प्रथम पुरुषः एकवचनम्। एनं विशेषणं मांसखण्डं विशेष्यः। अब इस मांसखंड को सुखपूर्वक खाता हूँ ऐसा उसने सोचा। ततः च कस्याप्याम्रवृक्षस्य शाखायाम् उपाविशत्। ततः अव्ययः च अव्ययः कस्य सर्वनाम पुल्लिंग किं शब्दः षष्ठी विभक्तिः एकवचनम्। अपि अव्ययः आम्रवृक्षस्य अकारान्तः पुल्लिंगः आम्रवृक्षशब्दः षष्ठी विभक्तिः एकवचनं। शाखायाम् आकारान्तः स्त्रीलिंगः शाखा शब्दः सप्तमी विभक्तिः एकवचनम्। उपाविशत् उपपूर्वक विषप्रवेशने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। कस्य विशेषणम् आम्रवृक्षस्य विशेष्यः। उसके बाद किसी आम पेड़ के शाखा पर बैठा। तस्मिन्नेव काले तत्र आगच्छत् कश्चित् शृगालः। तस्मिन् सर्वनाम पुल्लिंग तत् शब्दः सप्तमी विभक्तिः एकवचनम्। एव अव्ययः काले अकारान्तः पुल्लिंगः कालशब्दः सप्तमी विभक्तिः एकवचनं। तत्र अव्ययः आगच्छत् गम्लरि गतौ धातुः लङ् लकार प्रथमपुरुषः एकवचनं। कश्चित् अव्ययः शृगालः अकारान्तः पुल्लिंगः शृगालशब्दः प्रथमा विभक्तिः एकवचनं। तस्मिन् विशेषणं काले विशेष्यः। कश्चित् विशेषणं शृगालः विशेष्यः। उसी समय वहाँ एक शृगाल आया। अपश्यच्च तं वायसं मांसखण्डं च। अपश्यत् दृशिर्प्रेक्षणे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। च अव्ययः तं सर्वनाम पुल्लिंग तत् शब्दः द्वितीया विभक्तिः एकवचनं। वायसम् अकारान्तः पुल्लिंगः वायसशब्दः द्वितीया विभक्तिः एकवचनं। मांसखण्डम् अकारान्तः पुल्लिंगः मांसखण्डशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः तं विशेषणं वायसं विशेष्यः मांसखण्डं विशेष्यः। और उस कौवे और मांसखंड को देखा। अहो सरसः अयं मांसखण्डः। अहो अव्ययः सरसः अकारान्तः पुल्लिङ्गः सरसशब्दः प्रथमा विभक्तिः एकवचनम्। अयं
सर्वनाम पुल्लिंग इदं शब्दः प्रथमा विभक्तिः एकवचनं मांसखण्डः अकारान्तः पुल्लिङ्गः मांसखण्डशब्दः प्रथमा विभक्तिः एकवचनं सरसः अयं विशेषणे मांसखण्डः विशेष्यः रसेन सह सरसः ओहो यह मांसखंड रसीला है। वृक्षस्थात् वायसात् तं कथमपि हरामि वृक्षस्थात् अकारान्तः पुल्लिङ्गः वृक्षस्थ शब्दः पंचमी विभक्तिः एकवचनं वायसात् अकारान्तः पुल्लिङ्गः वायस शब्दः पंचमी विभक्तिः एकवचनं तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं कथम अव्ययः अपि अव्ययः हरामि ह्रीय हरणे धातुः लट्लकार उत्तमपुरुषः एकवचनं वृक्षस्थात् विशेषणं वायसात् विशेष्यः वृक्षे तिष्ठति इति वृक्षस्थः तस्मात् वृक्षस्थात् वृक्ष पर बैठे हुए कौवे से उसको कैसे भी छीनता हूँ कः खलु उपायः कर्तव्यः अत्र कः सर्वनाम पुल्लिंग किं शब्दः प्रथमा विभक्तिः एकवचनं खलु अव्ययः उपायः अकारान्तः पुल्लिङ्गः उपाय शब्दः प्रथमा विभक्तिः एकवचनं कर्तव्यः अकारान्तः पुल्लिङ्गः कर्तव्य शब्दः प्रथमा विभक्तिः एकवचनं अत्र अव्ययः कः विशेषणम् उपायः विशेष्यः कर्तव्यः विशेषणम् यहाँ कौन सा उपाय करना चाहिए भवतु एवं करोमि भवतु अव्ययः एवं अव्ययः करोमि डुक्रिय करणे धातुः लट लकार उत्तम पुरुषः एकवचनम् अच्छा ऐसा करता हूँ इत्यचिन्तयत् सः जम्बूकः इति अव्ययः अचिन्तयत् चिति संजाने धातुः लङ् लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं जम्बूकः अकारान्तः पुल्लिङ्गः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनं सः विशेषणं जम्बूकः विशेष्यः वह सियार ऐसा सोचा तदनुरोधात् सः वायसं शाठ्येन अवर्णयत् तदनुरोधात् अकारान्तः पुल्लिङ्गः तदनुरोधशब्दः पंचमी विभक्तिः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं वायसम् अकारान्तः पुल्लिङ्गः वायसशब्दः द्वितीया विभक्तिः एकवचनं शाठ्येन अकारान्तः नपुंसकलिङ्ग शाठ्यशब्दः तृतीया विभक्तिः एकवचनं अवर्णयत् वर्णक्रिया विस्तार गुणवचनेषु धातुः लङ् लकार प्रथमपुरुषः एकवचनं स चासो अनुरोधश्च तदनुरोधः तस्मात् तदनुरोधात् उस अनुरोध से वह कौवे की धूर्तता से प्रशंसा किया अयि रमणीय विहगराज किमप्यपूर्वं तव लावण्यम् अयि अव्ययः रमणीय अकारान्तः पुल्लिङ्गः रमणीय शब्दः संबोधन प्रथमा विभक्तिः एकवचनं विहगराज अकारान्तः पुल्लिङ्गः विहगराज शब्दः संबोधन प्रथमा विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः अपूर्वम् अकारान्तः नपुंसकलिङ्ग अपूर्व शब्दः प्रथमा विभक्तिः एकवचनं तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं लावण्यम् अकारान्तः नपुंसकलिङ्ग लावण्य शब्दः प्रथमा विभक्तिः एकवचनं रमणीय विशेषणं विहगराज विशेष्यः किम् अपूर्वं विशेषणे लावण्यं विशेष्यः विहाय सा गच्छति इति विहगः विहगानां राजा विहगराजः न पूर्वम अपूर्वम हे सुंदर पक्षियों के राजा तेरा अपूर्व सौंदर्य है न कदापि मया त्वत्सदृशः विहगः पुरा दृष्टः न अव्ययः कदा अव्ययः अपि अव्ययः मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं त्वत्सदृशः अकारान्तः पुल्लिङ्गः त्वत्सदृश शब्दः प्रथमा विभक्तिः एकवचनं विहगः अकारान्तः पुल्लिङ्गः विहग शब्दः प्रथमा विभक्तिः एकवचनं पुरा अव्ययः दृष्टः अकारान्तः पुल्लिङ्गः दृष्ट शब्दः प्रथमा विभक्तिः एकवचनं त्वत्सदृशः विशेषणं विहगः विशेष्यः दृष्टः विशेषणं त्वया सदृशः त्वत्सदृशः मेरे द्वारा तेरे समान पक्षी पहले कभी नहीं देखा गया
अतीव मनोज्यः तव वर्णः सुरूपा च चञ्चुः। अतीव अव्ययः मनोज्यः अकारान्तः पुल्लिङ्गः मनोज्यशब्दः प्रथमाविभक्तिः एकवचनं। तव सर्वनाम युष्मत् शब्दः षष्ठीविभक्तिः एकवचनं। वर्णः अकारान्तः पुल्लिङ्गः वर्णशब्दः प्रथमाविभक्तिः एकवचनं। सुरूपा आकारान्तः स्त्रीलिङ्गः सुरूपा शब्दः प्रथमाविभक्तिः एकवचनं। च अव्ययः चञ्चुः उकारान्तः स्त्रीलिङ्गः चञ्चुशब्दः प्रथमाविभक्तिः एकवचनं। मनोज्यः विशेषणं वर्णः विशेष्यः। सुरूपा विशेषणं चञ्चुः विशेष्यः। सुष्ठु रूपं यस्याः सा सुरूपा। तेरा मनोहर रंग और सुंदर रूप वाला चोंच। तव गतिः अपि बहु मनोहरा वर्तते। तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। गतिः इकारान्तः स्त्रीलिङ्गः गतिशब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः बहु अव्ययः मनोहरा आकारान्तः स्त्रीलिङ्गः मनोहरा शब्दः प्रथमा विभक्तिः एकवचनं। वर्तते वृत्तुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। मनोहरा विशेषणं गतिः विशेष्यः। तेरा चाल भी बहुत मनोहर है। तथैव तव स्वरः अपि मधुरः स्यात् इति मे तर्कः। तथैव अव्ययः तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। स्वरः अकारान्तः पुल्लिङ्गः स्वरशब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः मधुरः अकारान्तः पुल्लिङ्गः मधुरशब्दः प्रथमा विभक्तिः एकवचनं। स्यात् असभुवि धातुः विधिलिङ्ग् लकार प्रथमपुरुषः एकवचनम्। इति अव्ययः मे सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। तर्कः अकारान्तः पुल्लिङ्गः तर्कशब्दः प्रथमा विभक्तिः एकवचनं। मधुरः विशेषणं स्वरः विशेष्यः। वैसे ही तेरा स्वर भी मधुर हो ऐसा मेरा अनुमान है। तव मधुरं गानं श्रोतुम् इच्छामि। तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। मधुरम् अकारान्तः नपुंसकलिङ्ग मधुरशब्दः द्वितीया विभक्तिः एकवचनं। गानम् अकारान्तः नपुंसकलिङ्ग गानशब्दः द्वितीया विभक्तिः एकवचनं। श्रोतुम् अव्ययः इच्छामि इषु इच्छायां धातुः लट् लकार उत्तमपुरुषः एकवचनं। मधुरम विशेषणम गानम विशेष्यः। तेरे मधुर गीत को सुनना चाहता हूँ। कृपया तर्हि गीयताम मधुरालापैः। कृपया आकारान्तः स्त्रीलिङ्गः कृपा शब्दः तृतीया विभक्तिः एकवचनं। तर्हि अव्ययः गीयताम गै शब्दे धातुः कर्मणि लोट् लकार प्रथमपुरुषः एकवचनं। मधुरालापैः अकारान्तः पुल्लिङ्गः मधुरालाप शब्दः तृतीया विभक्तिः बहुवचनं। तो कृपा करके मधुर आवाज़ों से गाओ। तेन प्रीतः अहम गच्छामि गृहम् इति। तेन सर्वनाम नपुंसकलिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं। प्रीतः अकारान्तः पुल्लिङ्गः प्रीतशब्दः प्रथमा विभक्तिः एकवचनं। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं। गच्छामि गम्लरि गतौ धातुः लट् लकार उत्तमपुरुषः एकवचनं। गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनं। इति अव्ययः उससे प्रसन्न मैं घर जाता हूँ ऐसा। एतां मिथ्यास्तुतिं श्रुत्वा वायसः आत्मनः यथार्थं रूपं गतिं स्वरं च व्यस्मरत्। एतां सर्वनाम स्त्रीलिङ्ग एतत् शब्दः द्वितीया विभक्तिः एकवचनं। मिथ्यास्तुतिम् इकारान्तः स्त्रीलिङ्गः मिथ्यास्तुतिशब्दः द्वितीया विभक्तिः एकवचनं। श्रुत्वा अव्ययः वायसः अकारान्तः पुल्लिङ्गः वायसशब्दः प्रथमा विभक्तिः एकवचनं। आत्मनः नकारान्तः पुल्लिङ्गः आत्मन् शब्दः षष्ठी विभक्तिः एकवचनं। यथार्थम् अकारान्तः नपुंसकलिङ्ग यथार्थशब्दः द्वितीया विभक्तिः एकवचनं। रूपम् अकारान्तः नपुंसकलिङ्ग रूपशब्दः द्वितीया विभक्तिः एकवचनं। गतिम् इकारान्तः स्त्रीलिङ्गः गतिशब्दः द्वितीया विभक्तिः एकवचनं। स्वरम् अकारान्तः पुल्लिङ्गः स्वरशब्दः द्वितीया विभक्तिः एकवचनं। च अव्ययः व्यस्मरत् विपूर्वक स्मृ आध्याने धातुः लङ् लकार प्रथमपुरुषः एकवचनं। एतां विशेषणं मिथ्यास्तुतिं विशेष्यः। मिथ्या च सा स्तुतिश्च मिथ्यास्तुतिः तां मिथ्यास्तुतिम्। इस मिथ्यास्तुति को सुनकर कौवा अपने यथार्थ रूप चाल और स्वर को भूल गया। तस्यां शाखायां च प्रथमम् इतस्ततः अनृत्यत। तस्यां
सर्वनाम स्त्रीलिंग तत् शब्दः सप्तमी विभक्तिः एकवचनं शाखायाम्। आकारान्तः स्त्रीलिंगः शाखा शब्दः सप्तमी विभक्तिः एकवचनं च अव्ययः प्रथमम्। अव्ययः इतस्ततः अव्ययः अनृत्यत्। नृति गात्र विक्षेपे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। तस्यां विशेषणं शाखायां विशेष्यः। और पहले उस शाखा पर इधर उधर नाचा। तेन नृत्येन प्रीतः जम्बूकः वदति स्म। तेन सर्वनाम नपुंसकलिंग तत्शब्दः तृतीया विभक्तिः एकवचनं नृत्येन। अकारान्तः नपुंसकलिंग नृत्य शब्दः तृतीया विभक्तिः एकवचनं प्रीतः। अकारान्तः पुल्लिंगः प्रीतशब्दः प्रथमा विभक्तिः एकवचनं जम्बूकः। अकारान्तः पुल्लिंगः जम्बूकशब्दः प्रथमा विभक्तिः एकवचनं वदति। वदव्यक्तायां वाचे धातुः लट्लकार प्रथमपुरुषः एकवचनं स्म अव्ययः। तेन विशेषणं नृत्येन विशेष्यः। प्रीतः विशेषणं जम्बूकः विशेष्यः। उस नृत्य से प्रसन्न सियार कहता था, अहो सत्यमेव मनोहरम तव नृत्यम। अहो अव्ययः सत्यम। अकारान्तः नपुंसकलिंग सत्य शब्दः प्रथमा विभक्तिः एकवचनं एव अव्ययः। मनोहरम अकारान्तः नपुंसकलिंग मनोहर शब्दः प्रथमा विभक्तिः एकवचनं तव। सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। नृत्यम अकारान्तः नपुंसकलिंग नृत्य शब्दः प्रथमा विभक्तिः एकवचनं। मनोहरम विशेषणं नृत्यम विशेष्यः। ओहो सत्य ही तेरा नृत्य मनोहर है। एतादृशं नृत्यं कर्तुं मयूरः अपि न समर्थः। एतादृशम् अकारान्तः नपुंसकलिंग एतादृश शब्दः द्वितीया विभक्तिः एकवचनं। नृत्यम् अकारान्तः नपुंसकलिंग नृत्य शब्दः द्वितीया विभक्तिः एकवचनं। कर्तुम् अव्ययः मयूरः अकारान्तः पुल्लिंगः मयूर शब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः न अव्ययः। समर्थः अकारान्तः पुल्लिंगः समर्थ शब्दः प्रथमा विभक्तिः एकवचनं। एतादृशं विशेषणं नृत्यं विशेष्यः। समर्थः विशेषणं मयूरः विशेष्यः। इस प्रकार के नृत्य को मोर भी नहीं कर सकता है। मोर भी करने में समर्थ नहीं। नूनं नृत्यवत् तव गानमपि मनोहरं स्यात् इति मे तर्कः। नूनम् अव्ययः नृत्यवत् अव्ययः तव सर्वनाम युष्मत् शब्दः षष्ठी विभक्तिः एकवचनं। गानम् अकारान्तः नपुंसकलिंग गानशब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः मनोहरम् अकारान्तः नपुंसकलिंग मनोहर शब्दः प्रथमा विभक्तिः एकवचनं। स्यात् असभुवि धातुः विधिलिंग लकार प्रथमपुरुषः एकवचनम् इति अव्ययः मे। सर्वनाम अस्मत् शब्दः षष्ठी विभक्तिः एकवचनं। तर्कः अकारान्तः पुल्लिंगः तर्कशब्दः प्रथमा विभक्तिः एकवचनं। नृत्य इव नृत्यवत्। मनोहरं विशेषणं गानं विशेष्यः। निश्चय से नृत्य के समान तेरा गान भी तेरा गीत भी मनोहर हो, ऐसा मेरा अनुमान है। कोकिलः अपि त्वादृशं गातुं न समर्थः इति अहं मन्ये। कोकिलः अकारान्तः पुल्लिंगः कोकिल शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः त्वादृशम् अकारान्तः पुल्लिंगः त्वादृश शब्दः द्वितीया विभक्तिः एकवचनं। गातुम् अव्ययः न अव्ययः। समर्थः अकारान्तः पुल्लिंगः समर्थ शब्दः प्रथमा विभक्तिः एकवचनम् इति अव्ययः। अहं सर्वनाम अस्मत् शब्दः प्रथमा विभक्तिः एकवचनं मन्ये। मनज्ञाने धातुः लट् लकार उत्तमपुरुषः एकवचनं। कोयल भी तेरे समान गाने में समर्थ नहीं, ऐसा मैं मानता हूँ। तर्हि हे रम्य विहग कृपया गीयताम् इति। तर्हि अव्ययः हे अव्ययः रम्य अकारान्तः पुल्लिंगः रम्य शब्दः संबोधन प्रथमा विभक्तिः एकवचनं। विहग अकारान्तः पुल्लिंगः विहग शब्दः प्रथमा विभक्तिः संबोधन प्रथमा विभक्तिः एकवचनं। कृपया आकारान्तः स्त्रीलिंगः कृपा शब्दः तृतीया विभक्तिः एकवचनं। गीयताम् गै शब्दे धातुः कर्मणि लोट् लकार
प्रथमपुरुषः एकवचनम् इति अव्ययः। रम्य विशेषणम विहग विशेष्यः। तो हे सुंदर पक्षी, कृपा करके गाओ। तत्क्षणं वायसः गानं प्रारभत। तत्क्षणम् अकारान्तः पुल्लिङ्गः, तत्क्षण शब्दः द्वितीया विभक्तिः एकवचनं, वायसः अकारान्तः पुल्लिङ्गः, वायस शब्दः प्रथमा विभक्तिः एकवचनं, गानम् अकारान्तः नपुंसकलिङ्ग, गानशब्दः द्वितीया विभक्तिः एकवचनं, प्रारभत प्रपूर्वक रभराभस्य धातुः, लङ्लकार प्रथमपुरुषः एकवचनं, स चासो क्षणश्च तत्क्षणः तं तत्क्षणम्। उसी क्षण कौवा गाना प्रारंभ किया। सपद्येव तस्य विवृतान्मुखात् भूमौ पतितः मांसखण्डः। सपदि अव्ययः एव अव्ययः तस्य सर्वनाम नपुंसकलिङ्ग, तत्शब्दः षष्ठी विभक्तिः एकवचनं, विवृतात् अकारान्तः नपुंसकलिङ्ग, विवृतशब्दः पंचमी विभक्तिः एकवचनं, मुखात् अकारान्तः नपुंसकलिङ्ग, मुखशब्दः पंचमी विभक्तिः एकवचनं, भूमौ इकारान्तः स्त्रीलिङ्गः, भूमिशब्दः सप्तमी विभक्तिः एकवचनं, पतितः अकारान्तः पुल्लिङ्गः, पतितशब्दः प्रथमा विभक्तिः एकवचनं, मांसखण्डः अकारान्तः पुल्लिङ्गः, मांसखण्डशब्दः प्रथमा विभक्तिः एकवचनं, विवृतात् विशेषणं मुखाद् विशेष्यः, पतितः विशेषणं मांसखण्डः विशेष्यः। शीघ्र ही उसके खुले हुए मुख से मांसखंड भूमि पर गिरा। सत्वरम च ग्रसितः श्रृगालेन। सत्वरम अकारान्तः नपुंसकलिङ्ग, सत्वर शब्दः प्रथमा विभक्तिः एकवचनं, च अव्ययः, ग्रसितः अकारान्तः पुल्लिङ्गः, ग्रसित शब्दः प्रथमा विभक्तिः एकवचनं, श्रृगालेन अकारान्तः पुल्लिङ्गः, श्रृगाल शब्दः तृतीया विभक्तिः एकवचनं। शीघ्र ही सियार के द्वारा खा लिया गया। अहो धूर्तः जम्बूकः। अहो अव्ययः, धूर्तः अकारान्तः पुल्लिङ्गः, धूर्त शब्दः प्रथमा विभक्तिः एकवचनं, जम्बूकः अकारान्तः पुल्लिङ्गः, जम्बूक शब्दः प्रथमा विभक्तिः एकवचनं, धूर्तः विशेषणं, जम्बूकः विशेष्यः। ओहो धूर्त सियार। अहो मूढ़ः वायसः। अहो अव्ययः, मूढ़ः अकारान्तः पुल्लिङ्गः, मूढ़ शब्दः प्रथमा विभक्तिः एकवचनं, वायसः अकारान्तः पुल्लिङ्गः, वायस शब्दः प्रथमा विभक्तिः एकवचनं, मूढ़ः विशेषणं, वायसः विशेष्यः। ओहो मूर्ख कौवा। इति 25 पाठः।